भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिर्व्यक्षेमदेवहितैर्यदायुः ॐ स्वस्तिम इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्व स्वस्ति नाक्षो अरिष्टने स्वस्ति नो बृहस्पतिर्दा ओ शांति शांति शांति, शांति हरि ओ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षाद् आत्मासि नित्यं ऋतं वच्मि सत्यं वचमी अवत्स्वं माम अववक्तारं अवश्रूतारं अवदातारं अवधातारं अवानूचानम अवशिष्यं अवपश्चात तात अवपुरस्तात अवोत्तरातात अवदक्षिणातात अवचूर्ध्वात

<mí> सर्वं जगदिदन्त्वत्तस्तिष्ठति सर्वं जगदिदन्त्वलयमेष्यति सर्वं जगदिदन्त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वाय योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणु एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः मिश्रुदायत्री छंदा गणपतिर्देता ओं गंगणपत नम एक विमे वक्रतुंडा धीमह तो दी प्रचोदया एकदुस्त पाशमकुशारिण वरदर्बिभ्राणम

स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः एतद् अथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापन्नाशयति प्रातरधीयानो रात्रिकृतं पापन्नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षञ्च च विन्दति इदम् अथर्वशीर्षम् अशिष्यायन देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनात् ययं काममधीते तं तमनेन साधये अनेन गणपतिम अभिषंचति सवाग्मी भवति चतुर्थ्यां मनश्ननं जपति सविद्यावान भवति इत्यथर्वण वाक्यं ब्रह्माद्यावर्णं विद्यात् नविभेति कदाचनेति यो दुर्वांकुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान भवति समीधावान भवति यो मोदकसहस्रेण यजति स वांछित फलमवाप्नोति यस्साज्य समिद्धिरयजति स सर्वल्लवते सर्वल्लवते अष्ट ब्राह्मणान सम्यग्राहयित्वा भवति सूर्यग्रहे महानद्यां प्रतिमा महादोषात् सिद्धमंत्रो भवती महा प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इुपनिषद ॐ सहनाववतु सह सहवीर्यं भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः

स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्षोऽष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिर्व्यक्षेमदेवहितै यदायुः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न विश्ववेदाः स्वस्ति नस्तार्क्षो अरिष्टनेमिः स्वस्ति नो बृहस्